दशमस्कन्धः अथ सप्तत्रिंशोऽध्यायः 37th chapter। श्रीशुक उवाच येषीतु कंसः प्रहितः पुरैर्महीम् महाहयो निर्जरयन्मनोजवः सटावधूताभ्रविमानसङ्कुलम् कुर्वन्नभो हीशितभीषिताखिलः विशालनेत्रो विकटास्य कोटरो बृहत्कलो नीलमहाम्बुदोपमः दुराशय कंसहितं चिकीर्षुः रजंसनन्दस्य जगाम कंपयन् विशालनेत्रो विकटास्य कोटरो बृहत्कलो नीलमहाम्बुदोपमः दुराशयः कंसहितं चिकीर्षुः रजंसनन्दस्य जगाम कंपयन् त्रासयन्तं भगवान् स्वगोकुलम् तद्धेशितैर्बालविभूमिताम्बुदम् आत्मानमाजो मृगयन्तमग्रणीः उपाह्वयत्सव्यनदन् मृगेन्द्रवत् त्रासयन्तं भगवान् स्वगोकुलम् तद्धेशितैर्बालविभूमिताम्बुदम् आत्मानमाजो मृगयन्तमग्रणीः उपाह्वयत्सव्यनदन् मृगेन्द्रवत् ततं निशाम्य अभिमुखो मुखेन पिबन्नाभ्यद्रवत्यमर्शनः कंपिबन्निवाभ्यद्रवत्यमर्शनः जघानपद्भ्यामरविन्दलोचनम् दुरासदः चण्डजवो दुरत्ययः अभिमुखो मुखेन कंपिबन्निवाभ्यद्रवदत्यमर्शनः जघानपद्भ्यामर
तद्वञ्चयित्वा तमधोक्षजोरुषा तद्वञ्चयित्वा तमधोक्षजोरुषा तद्वञ्चयित्वा तमधोक्षजोरुषा प्रगृह्य दोर्भ्यां परिविद्य पादयोः प्रगृह्यदोर्भ्यां परिविद्य पादयोः प्रगृह्य दोर्भ्यां परिविद्य पादयोः सावज्ञमुत्सृज्य धनुष्शतान्तरे सावज्ञमुत्सृज्य धनुष्शतान्तरे सावज्ञमुत्सृज्य धनुष्शतान्तरे यथोरगं तार्क्ष्यसुतो व्यवस्थितः यथोरगं तार्क्ष्यसुतो व्यवस्थितः यथोरगं तार्क्ष्यसुतो व्यवस्थितः तद्वञ्चयित्वा तमधोक्षजोरुषा प्रगृह्य दोर्भ्यां परिविद्य पादयोः सावज्ञमुत्सृज्य धनुष्शतान्तरे यथोरगं तार्क्ष्यसुतो व्यवस्थितः लब्धसंख्यः पुनरुत्थितोरुषा लब्धसंज्ञः पुनरुत्थितोरुषा लब्धसंज्ञः पुनरुत्थितोरुषा यादाय केशीतरसा पदधरिम् यादायके शीतरसा पदधरिम् यादायके शीतरसा पदधरिम् सोऽप्यस्य वक्त्रे भुजमुत्तरं स्मयन् सोऽप्यस्य भद्रे भुजमुत्तरं स्मयन् सोऽप्यस्य भद्रे भुजमुत्तरं स्मयन् प्रवेशयामास यथोरगं बिले प्रवेशयामास यथोरगं बिले प्रवेशयामास यथोरगं बिले सलब्धसंज्ञमुत्थितोरुषा यादायके शीतरसा पदधरिम् सोऽप्यस्य भद्रे भुजमुत्तरं स्मयन् प्रवेशयामास यथोरगं बिले दन्तानि पेतुः भगवद्भुजस्पृशः दन्तानि पेतुः भगवद्भुजस्पृशः दन्तानि पेतुः भगवद्भुजस्पृशः केशिनस्तप्तमयस्पृशो यथा तेकेशिनस्तप्तमयस्पृशो यथा तेकेशिनस्तप्तमयस्पृशो यथा बाहुश्च तद्देहगतो महात्मनो बाहुश्च तद्देहगतो महात्मनो बाहुश्च तद्देहगतो महात्मनो यथा मयः सम्भवृधे उपेक्षितः यथा मयः सम्भवृधे उपेक्षितः यथा मयः सम्भवृधे उपेक्षितः दन्तानि पेतुः भगवद्भुजस्पृशः तेकेशिनस्तप्तमयस्पृशो यथा बाहुश्च तद्देहगतो महात्मनो यथा मयः सम्भवृधे उपेक्षितः समेधमानेन स कृष्णबाहुना समेधमानेन स कृष्णबाहुना समेधमानेन स कृष्णबाहुना रुद्धवायुः चरणांश्च विक्षिपन् निरुद्धवायोः चरणांश्च विक्षिपन् निरुद्धवायोः चरणांश्च विक्षिपन् रस्विन्नगात्रः परिवृत्तलोचनः प्रस्मिन्नगात्रः परिवृत्तलोचनः प्रस्मिन्नगात्रः परिवृत्तलोचनः अपातलेण्डं विसृजन् क्षितौ व्यसुः पातलेण्डं विसृजन् क्षितौ व्यसुः पातलेण्डं विसृजन् क्षितौ व्यसुः समेधमानेन च कृष्णबाहुना निरुद्धवायोः चरणांश्च विक्षिपन् प्रस्मिन्नगात्रः परिवृत्तलोचनः अपातलेण्डं विसृजन् क्षितौ व्यसुः तद्धेहतः कर्कटिका फलोपमाद देहतः कर्कटिका फलोपमाद तद्देहतः कर्कटिका फलोपमाद व्यसोरपाकृष्य भुजं महाभुजः व्यसोरपाकृष्य भुजं महाभुजः व्यसोरपाकृष्य भुजं महाभुजः
अविस्मितः अयत्नहतादिरुत्स्मयैः अविस्मितः अयत्नहतादिरुत्स्मयैः अविस्मितः अयत्नहतादिरुत्स्मयैः अविस्मितः अयत्नहतादिरुत्स्मयैः अविस्मितः अयत्नहतादिरुत्स्मयैः अविस्मितः अयत्नहतादिरुत्स्मयैः प्रसूनवर्षैर्दिविषद्भिरीडितः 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 तद्देहतः कर्कटिकाफलोपमाद यशोरपाकृष्य भुजं महाभुजः अविस्मितः अयत्नहतादिरुत्स्मयैः प्रसूनवर्षैर्दिविषद्भिरीडितः देवर्षिरुपसङ्गम्य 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 भागवतप्रवरो नृप भागवतप्रवरो नृप भागवतप्रवरो नृप कृष्णम् अक्लिष्टकर्माणम् कृष्णम् अक्लिष्टकर्माणम् कृष्णम् अक्लिष्टकर्माणम् रहसि एतदभाषत रहसि एतदभाषत रहसि एतदभाषत देवर्षिरुपसङ्गम्य भागवतप्रवरो नृप कृष्णम् अक्लिष्टकर्माणम् रहसि एतदभाषत कृष्ण कृष्णा प्रमेयात्मन् कृष्णा प्रमेयात्मन् कृष्ण कृष्णा प्रमेयात्मन् योगेशा जगदीश्वरा योगेशा जगदीश्वरा योगेशा जगदीश्वरा वासुदेवाखिलावास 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 सात्वता प्रवरः प्रभो साततां प्रवर प्रभो साततां प्रवर प्रभो कृष्ण कृष्णा प्रमेयात्मन् योगेश जगदीश्वरा वासुदेवाखिलावास सात्वतां प्रवर प्रभो परमात्मा सर्वभूतानां त्वमात्मा सर्वभूतानां त्वमात्मा सर्वभूतानाम् एको ज्योतिर्वैधसाम् एको ज्योतिर्वैधसाम् एको ज्योतिर्वैधसाम् गूढो गुहाशयः साक्षी गूढो गुहाशयः साक्षी गूढो गुहाशयः साक्षी महापुरुष ईश्वरः महापुरुष ईश्वरः महापुरुष ईश्वरः त्वमात्मा सर्वभूतानाम् एको ज्योतिर्वैधसाम् गूढो गुहाशयः साक्षी महापुरुष ईश्वरः आत्मना आत्माश्रयः पूर्वम् आत्मना आत्माश्रयः पूर्वम् आत्मना आत्माश्रयः पूर्वम् मायया ससृजे गुणान् मायया ससृजे गुणान् मायया ससृजे गुणान् तैरिदं सत्यसङ्कल्पः तैरिदं सत्यसङ्कल्पः तैरिदं सत्यसङ्कल्पः यजसि अत्सि अवसीश्वरः सृजसि अस्सि अवसीश्वरः सृजसि अस्सि अवसीश्वरः आत्मना आत्माश्रयः पूर्वम् मायया ससृजे गुणान् तैरिदं सत्यसङ्कल्पः सृजसि अस्सि अवसीश्वरः तत्त्वं भूधरभूतानां सत्तं भूधरभूतानां सत्तं भूधरभूतानां दैत्यप्रमथरक्षसाम् दैत्यप्रमथरक्षसां दैत्यप्रमथ
रक्षसाम् अवतीर्णो विनाशाय अवतीर्णो विनाशाय अवतीर्णो विनाशाय हेतूनां रक्षणाय च सेतूनां रक्षणाय च सेतूनां रक्षणाय च सत्यं भूचरभूतानां दैत्यप्रमुखरक्षसाम् अवतीर्णो विनाशाय सेतूनां रक्षणाय च याते निहतो दैत्यो दृष्ट्याते निहतो दैत्यो दृष्ट्याते निहतो दैत्यो लीलयायं महया कृतिः लीलयायं मया कृतिः लीलयायं मया कृतिः यस्य हेषितसन्त्रस्ताः यस्य हेषितसन्त्रस्ताः यस्य हेषितसन्त्रस्ताः यस्य हेषितसन्त्रस्ताः यस्य हेषितसन्त्रस्ताः यस्य हेषितसन्त्रस्ताः यजन्ति अनिमिषादिवम् यजन्ति अनिमिषादिवम् यजन्ति अनिमिषादिवम् यज्ञाते निहतो दैत्यो लीलयाहं मया कृतिः यस्य हेषितसन्त्रस्ताः यजन्ति अनिमिषादिवम् श्रीहरये नमः श्रीहरये